श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं द्वात्रिंशः सर्गः। विद्युज्जिह्वेन दर्शितं शीर्षं धनुष्य रामस्य विलोक्य जानकी बहु विललाप। तदैव केनचित् हूतेनाहूतो रावणः समन्त्र्यामात्यैः सेनां सन्नाहयामास। सा सीता तच्छिरो दृष्ट्वा तच्च कार्मुक उत्तमं सुग्रीव प्रतिसं सर्गमाख्यातं च हनुमता नयने मुखवर्णं च भर्तुस्तत्सदृशं मुखं केशान् केशान् तदेशं च तं च चूडामणिं शुभम्। एतैः सर्वैरभिज्ञानैरभिज्ञाय सुदुःखिता विजग र्हेत्र कैकेयीं क्रोशन्ती कुररीयतां। सकामा भव कैकेयी हतोऽयं कुलनन्दनः कुलमुत्सादितं सर्वं त्वया कलह शीलयाम्। आर्येण किं नु कैकेय्याः कृतं रामेण विप्रियं यन्मया चीरवसनं दत्त्वा प्रवाजितो वनम्। एवमुक्त्वा तु वैदेही वेपमाना तपस्विनी जगाम जगतीं बाला छिन्ना तु कदलीयता। सा मुहूर्तात्मवाश्वस्य परिलप्यात चेतनां तच्छिरसमुपास्थाय विललापाय ते क्षणा। सहा हतास्मि महाबाहो वीरव्रतमनुव्रत इमां ते पश्चिमावस्थां गतास्मि विगता विधवा कृता। प्रथमं मरणं नार्या भर्तुर्वैगुण्यमुच्यते सुवृत्तसा साधुवृत्ताया संवृत्तस्त्वं ममाग्रतः महद्दुःखं प्रपन्नाय मग्नाय शोकसागरे। यो हि मामुद्यतत्रातुं सोऽपि त्वं विनिपातितः। माश्वश्रूर्मम कौसल्या त्वया पुत्रेण राघव वत्सला ते यथा धेनुर्विवत्सा वत्सला कृता। उद्दिष्टं दीर्घमायुस्ते देवज्ञैरपि राघव अनृतं वचनं तेषामल्पायुरसि राघव। अथवा नश्यति प्रज्ञा प्राज्ञस्यापि सतस्तव। पचत्येनं तथा कालो भूतानां प्रभवो ह्ययम् अदृष्टं मृत्युमापन्नः कस्मात् त्वं नयशास्त्रवित् व्यसनानामुपायज्ञः कुशलो ह्यसि वर्जने। तथा त्वं सम्परिष्वज्य रौद्रया नृशंसया कालरात्र्यायमाच्छिद्य हृतकमललोचनः। इह शेषे महाबाहो मां विहाय तपस्विनीं प्रियामव यथा नारीं पृथिवीं पुरुषशभ। अर्चितं सततं यन्नात् गन्धमाल्यैर्मया तव इदं ते मत्प्रियं वीर धनुकाञ्चनभूषितं। पित्रा दशरथेन त्वं श्वशुरेण ममानघ सर्वैश्च पितृभिः सार्धं नूनं स्वर्गे समागतः। दिवि नक्षत्रभूतं च महत्कर्म कृतं तथा पुण्यं राजर्षिवंशं त्वमात्मनः समुपेक्षसे। किं मां न प्रेक्षसे राजन् किं वां न प्रतिभाषसे। बालां बालेन सम्प्राप्तां भार्यां मां सहचारिणीं संश्रुतं गृह्णतापाणिं चरिष्यामीति यत्त्वया। स्मरन्नाम काकुत्स्थ नयन मामपि दुःखिताम्।
कस्मान् माम अपहायत्वं गतो गमिमतां गतो गतिमतां वर अस्माल्लोकादसुं लोकं त्यक्त्वा मामपि दुःखितां कल्याणैरुचिरं गात्रं परिष्वक्तं मयैव तु क्रव्यादैस्तच्छरीरं ते नूनं विपरिकृष्यते अग्रिष्टो मादि विपर्यत्वैर्वैरि वैरिष्टावानाप्त दक्षिणैः अग्निहोत्रेण संस्कारं केन त्वं न तु लप्स्यत्से प्रवज्यामुपमापन्नानां त्रयाणामेकमागतं परिप्रेक्ष्यति कौसल्या लक्ष्मणं शोकलालसा तस्याः पृच्छन्त्यावधं मित्रबलस्य च्यते तव चाख्यास्य ते नूनं निशायां राक्षसैर्वधं सा त्वां सुप्तं हतं ज्ञात्वा मां च रक्षो गृहं गतां हृदयेनावदीर्णेन न भविष्यति राघव मम हितोरना अनार्यायानघः पार्थिवात्मजः रामः सागरमुत्तीर्य वीर्यवान् गोष्पदे हतः अहं दाशरथेनोडा मोहात् स्वकुलपांसनी आर्यपुत्रस्य रामस्य भार्या मृत्युरजायत नूनमन्या मया जातिं वारितं दानमुत्तमं याहमद्यैव शोचामि भार्या सर्वातिशेरिह साधु दातय मां क्षिप्रं रामस्योपरि रावण समानय पतिं पत्न्या कुरु कल्याणमुत्तमं शिरसा मे शिरश्चास्य कायं कायेन योजय रावणानुगमिष्यामि गतिं भर्तुर्महात्मनः इतीव दुःखसंतप्ता विललापयते क्षणा भर्तुःशिरधनुश्चैव ददर्श जनकात्मजा एवं लालप्यमानायां सीतायां तत्र राक्षसः अभिचक्राम भर्त्रा भर्तारं मणिकस्तकृताञ्जलिः विजयस्वार्यपुत्रेति सोऽभिवाद्य प्रसाद्य च न्यवेदयत् अनुप्राप्तं प्रहस्तं वाहिनीपतिम् अमात्यै संहितः सर्वै प्रहस्तत्वाय वामुपस्थितः तेन दर्शनकामेन अहं प्रस्थापितः प्रभो नूनमस्ति महाराज राजभावात् क्षमान्वितः किञ्चित् आत्यधिकं कार्यं तेषां त्वं दर्शनं कुरु एतत् श्रुत्वा दशग्रीवो राक्षसः प्रीतिदेविनं प्रीतिवेदितम् अशोकवनिकां त्यक्त्वा मन्त्रिणं दर्शनं ययौ स तु सर्वं समस्तैव मन्त्रिभिः कृत्यमात्मनः सभां प्रविश्य विदधे निविदित्वा रामविक्रमम् अन्तर्धानं तु तच्छीर्षं तच्च कार्मकमुत्तमम् जगाम रावणस्यैव निर्यानसमन्तरं समनन्तरं राक्षसेन्द्रस्तुतैः सार्धं मन्त्रिभिर्भीमविक्रमैः समर्थयामास तदा रामकार्यविनिश्चयम् अचिदूरत् स्थितान् सर्वान् बलाध्यक्षान् हतैषिणः अब्रवीत् कालसदृशो रावणे राक्षसाधिपः अब्रवीत् कालसदृशो रावणो राक्षसाधिपः शीघ्रं बेरीनिनादेन स्फुटं कोनाहतेन मे समानयध्वं सैन्यानि वक्तव्यं च न कारणम् ततस्ततेति प्रतिगृह्य तद्वच दैव दूता सहसा महत्बलम् महद्दलम्
महद्बलं समानयं शैव समागतं च न वेदयन् भर्तरि युद्धकाङ्क्षिणी ततस्ततेति प्रतिगृह्य तद्वचस्तथैव द्रुतद्वता सहसा सह महद्बलं समानयन् शैव समागतं च न वेदयन् भर्तरि युद्धकाङ्क्षिणी इत्याश्रये श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे द्वात्रिंशः सर्गः।